3 स्टार. ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलिदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं ऋतवचनी सत्यवचनी अवभक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचानवशिष्यम् अववचनादात् अवपुरस्तात् अवउत्तरादात् अवदक्षिणादात् अवशोधादात् अवधारादात् सर्वतो पाहि पाहि समन्तात् त्वं वाग्वयं चिन्मयं त्वमानन्दमयोऽसि त्वं ब्रह्ममयो त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तद्वजायते सर्वं जगदिदं तद्वसिष्ठति सर्वं जगदिदं त्वयि नश्यति सर्वं जगदिदं त्वयि